ओम श्री गुरुभ्यो नमः। हरिः ओम। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। हरिः ओम। नमः सभाभ्यां नमः सभीभ्यः। आदरणीय ज्येष्ठः पूजितायाः भक्ताः आध्यात्मिक मार्गस्य अन्वेषकाः च अद्यः अहं सनातन धर्मः इति अत्यन्तं गाम्भीरं महत्पूर्वकं च विषयं भवतां रक्ष समक्षं विवेचयितुम् इच्छामि। अध्ययन काले सनातन धर्मः इति शब्दः बहुधा श्रूयते। कदाचित् सः केवलं कस्यचित् धर्मस्य अथवा संप्रदायस्य नाम इति मन्यते, किन्तु अस्माकं शास्त्राणां सम्यक् अध्ययनेन ज्ञातनेन यत् सनातनधर्मस्य अर्थः अत्यन्तं व्यापकः अस्ति। सनातनधर्मः केवलं धार्मिक परंपरा नास्ति, सः मानवजीवस्य शाश्वतः मार्गः अस्ति। सः व्यक्तिं समाज्यं प्रकृतिं सम्पूर्णं जगच्च सम्यक् धारयितुं मार्गदर्शनं करोति। सनातन शब्दस्य अर्थः किम्? सनातनः इति संस्कृतपदस्य नित्यम् अथवा शाश्वतम् अनादि अविनाशी इत्यर्थः। अस्य आरम्भस्य नास्ति, यस्य आरम्भस्य अन्तस्य नास्ति तत् सनातनम् इति उच्यते। अतः सनातनधर्म केचित् एकेषु पुरुषेण कदाचित् निर्मितः धर्म नास्ति। ऋषिभिः सनातनधर्मस्य सिद्धान्ता न निर्मिताः, अपि तु तैः अनुभूता साक्षात्कृताः च अस्भयं प्रदर्शिताः। विषयः सत्यस्य अन्वेषणं कृत्वा तस्य साक्षात्करणं प्राप्तवन्तः। तत् ज्ञानं गुरुशिष्य परंपरया अस्माकं समीपम् आगतम्। अतः सनातन धर्मः केवलं विश्व व्यवस्था नास्ति, सः अन्वेषणस्य साधनाया आत्मसंयमस्य आत्मसाक्षात्कारस्य च मार्गः अस्ति। किन्तु एकता प्रश्नम् तत्र धर्मः कः? धर्म शब्दः धृ इति धातो निष्पन्नः। धृ धातो अर्थः धारणं, धरणं वा समर्थनं। तत उक्तं धारणात् धर्म इत्याहुः। यव्यक्तिं धारयति, परिवारं धारयति, समाज्यं धारयति, जगच्च धारयति, सः धर्मः। धर्मः केवलं देवालयगमनं, पूजनं वा धार्मिक कर्म वा न भवति। एतानि धर्मस्य भाग्यरूपाणि भवन्ति, किन्तु धर्मस्य वास्तविकः अर्थः अधिकः व्यापः अस्ति। सम्यक् प्रकारेण जीवनं यापयितुं यः मार्गः स धर्मः। धर्मः च सदाचारः। महाभारते प्रसिद्धवचनं
अस्ति। धर्मो रक्षति रक्षितः। यदा वयं धर्मं रक्षामः तथा धर्म अस्मान् रक्षिति। यदि वयं सत्यं रक्षामः सत्यं अस्मान् रक्षति। यदि वयं न्यायं रक्षामः न्यायं समाज्यं रक्षति। यदि वयं प्रकृतिं रक्षामः प्रकृति अस्मान् धारयति। यदि वयं स्वस्य सदाचारं रक्षामः स एव सदाचार अस्माकं जीवनं रक्षति। अतः धर्म मनुष्यस्य उपरि आरोपितः भारः नास्ति। धर्म एव मानवजीवस्य रक्षतः अस्ति। सनातनधर्मस्य सत्यस्य महत्त्वं सनातनधर्मस्य प्रमुखेषु सिद्धान्तेषु एकः अस्ति सत्यम्। उपनिषत् उपदिश्यसि सत्यं वद धर्मं चर। सत्यं केवलं तत्र सत्यं केवलं सत्यवचनम् एव नास्ति। सत्यस्य अर्थः अस्ति मनसा वाचा कर्मणा च यथार्थजीवनं। यत् वयं चिन्तयामः तदेव वदामः। यद् वदामः तदेव आचरामः। मनः वाणी कर्म च यदा एव एकरूपं भवन्ति तदा अंतःकरणेन शान्ति जयते। तदर्थं सत्यं वद। अहिंसा तथा करुणा इत्यर्थः। सनातनधर्मस्य अन्य महत्पूर्वकं सिद्धान्तः अस्ति अहिंसा। अस्माकं शास्त्राणि सर्वेषु भूतेषु आत्मतत्त्वस्य दर्शनं शिक्षयन्ति। भगवद्गीतायां भगवान् परमकारुणिक भगवान् श्रीकृष्णः वदति विद्या विनय संपन्ने ब्राह्मणे गवि अस्तिनि सुनि चैव स्वपाके च पंडिता समदर्शिनः। अर्थात ज्ञानी पुरुषः सर्वेषु भूतेषु समदृष्टिं पश्यति इत्यर्थः केवलम् आत्मस्वरूपम् एव पश्यति। अस्य अर्थस्य नास्ति यत् सर्वे जनाः समानाः एव सन्ति। तदपि तद् वाच्यार्थं तत्र मुख्यार्थमस्ति। तत्र वचनस्य तत्र गीतास्य मुख्यार्थः अपि तु सर्वेषां भिन्नतानां मध्ये अपि एकमेव आत्मतत्त्वम् अस्ति इति ज्ञानी पश्यति। अतः दया करुणा प्रेम सेवा च सनातनधर्मस्य स्वाभाविकाः अङ्गाः भवन्ति। मानव जीवनस्य चत्वारः पुरुषार्थाः इति सम्यक् सर्वेषां जानीमः। सनातनधर्मस्य मानवजीवस्य अत्यन्तं सन्तुलितं दर्शनं प्रदर्शयति। मानवजीवस्य चत्वारः पुरुषार्थाः उक्ताः केवलं सर्वेषां जानीमः धर्म अर्थ काम मोक्षः इति। तत्र धर्मः शब्दस्य मुख्यार्थं सर्वेषां जानीमः। कर्तव्यस्य सदाचारस्य च पालनं धर्मः। अर्थस्य जीवन निर्वाहाय आवश्यकस्य धनस्य संपादनं, right way of earning the money. कामः धर्मसम्मतानाम् इच्छानां पूरणं। धर्ममार्गेण इच्छानां पूरणं।
मोक्षः सर्वबन्धानात् विमुक्तिं तथा आत्मज्ञानस्य प्राप्तिः इत्यर्थः। अतः सनातनधर्मः संसारजीवनं न निषेधयति, सः अस्मान् शिक्षयति संसारे जीवेत् किन्तु संसारस्य दासः न भवेत्। चतुराश्रम व्यवस्था सनातनधर्मे मानवजीवनं चतुराश्रमेषु विभक्तम् अस्ति। ब्रह्मचर्यं, गृहस्थाश्रमः, वानप्रस्थः, सन्यासिनः। ब्रह्मचारी आश्रमे विद्या, अध्ययनम्, अनुशासनं, चरित्र नियमनं च भवति। गृहस्थाश्रमे परिवारस्य समाजस्य च उत्तरदायित्वं स्वकृत्य जीवनं याप्यते। वानप्रस्थाश्रमे शनैः सांसारिक विषयेषु आसक्तिः न्यूनीक्रियते तथा आध्यात्मिकचिन्तनं वर्धयन्ते। सन्न्यासाश्रमेषु मनुष्यस्य सर्वसङ्कल्पसङ्गा परित्यज्य आत्मज्ञानस्य मोक्षाय च जीवनं समर्पयति। इति चत्वारि आश्रमाः। एवं सनातनधर्मः मानवजीवस्य सम्पूर्णयात्रायै मार्गदर्शनं करोति। भगवद्गीतायां सनातनं तत्त्वं तत्र सूचितुम् अर्हसि। भगवान् श्रीकृष्णः भगवद्गीतायां सनातनतत्त्वस्य महत्त्वं प्रतिपादयति। ममैवांसे जीवलोके जीवभूतः सनातनः मनःषष्ट्यानीन्द्रियाणि प्रकृतिस्थानि कर्षति। अर्थात अस्मान् जीवलोके स्थितः प्रत्येकः जीवः मम एव सनातनः अंशः अस्ति इति। देहः परिवर्तनशीलः अस्ति। बाल्यं यौवनं भवति, यौवनं वार्धक्यं भवति, किन्तु एतेषां सर्वेषां परिवर्तनानां साक्षी आत्मा नित्यः अस्ति। अतः भगवद्गीताः अस्मान् अनित्यं देहात् नित्यात्मतत्त्वस्य ज्ञानं प्रदीयति। सनातनधर्मस्य परं लक्ष्यं केवलं भाग्यापचारण पालनं नास्ति। सनातनधर्मः अस्मान् एवं मूलप्रश्नं पृच्छति, को अहम्? अर्थात किम् अहं केवलं शरीरं, किम् अहं केवलं मनः, किम् अहं केवलं नामः, रूपः, परिवार, व्यवसायः वा? उपनिषत् अस्मान् आत्मतत्त्वस्य अन्वेषणाय प्रेरयन्ति। तत्त्वमसि, अहं ब्रह्मास्मि इत्यादि वाक्यानि अस्मान् आत्मः परमात्मस्वरूपस्य ज्ञानं प्रतिनयन्ति। आत्मा एव ब्रह्म इति साक्षात्कारः सनातनधर्मस्य परं तत्त्वं। सनातनधर्मस्य सार्वभौमिकतया सनातनधर्मः केवलं कस्यचित् देशस्य जातिविशेषस्वा
संप्रदायस्य धर्म नास्तिः। सत्यं सार्वभौमिकं, करुणा सार्वभौमिकी, प्रेम सार्वभौमिकं, शांति सार्वभौमिकी, आत्मसंयमः सार्वभौमिकः। ऋग्वेदे प्रसिद्धवचनम् अस्ति। स एकः स एवंवित्। तदनन्तरम् अन्यदा ऋग्वेदः प्रसिद्धवचनम् अपि अस्ति। एकं सद्विभ्रा बहुधा वदन्ति। सत्यम् एकः अस्ति, किन्तु विद्वांसः तं सत्यं बहुभिः नामाभिः प्रकारैश्च कथयन्ति। अतः सनातनधर्मः विविधेषु आध्यात्मिक मार्गेषु आधरणभावं प्रदर्शयति। सनातनधर्मस्य संरक्षणम् अद्य अस्माकं सर्वेषां समक्षम् एकः महत्पूर्वं प्रश्नः सन्ति। कथं वयं सनातनधर्मं रक्षेम? सनातनधर्मस्य संरक्षणं केवलं तस्य विषया भाषणेन न भवति। यदि वयं सत्यम् आचरामः तर्हि वयं सनातनधर्मं रक्षामः। यदि वयं मातापितौ गुरौश्च सम्मानयाम तर्हि वयं सनातनधर्मं रक्षामः। यदि वयं समाजस्य सेवितुं कुर्मः तर्हि वयं सनातनधर्मं रक्षामः। यदि वयं प्रकृति रक्षामः तर्हि वयं सनातनधर्मं रक्षामः। यदि वयं शास्त्र अध्ययनं कुर्मः ध्यानं कुर्मः, जपं कुर्मः, आत्मज्ञानस्य मार्गे गच्छामः तर्हि वयं सनातनधर्मं रक्षामः। अतः सनातनधर्मं केवलं वक्तव्येन न रक्षति। सनातनधर्मः आचरणेन रक्षते। अहं पुनर्पृच्छति, यदि सनातनधर्मः केवलं वक्तव्येन न रक्षयते, सनातनधर्मः आचरणेन रक्षयते। सनातनधर्मः प्राचीनः अस्ति, किन्तु सः सर्वदा नूनम् एव। तदनन्तरम् उपनिषत् पृच्छति, पुरातनः पुरा अपि नव एव इति शङ्करभाष्यं। तत्र सः अतीतस्य परम्परा अस्ति, किन्तु वर्तमानजीवस्य अपि मार्गदर्शकः अस्ति। सः सदाचारात् आरभ्य आत्मज्ञानार्पणान्तरं मानवजीवनं नयति। सनातनधर्मः अस्मान् उपदिश्यति। धर्मेण जीवनं, सत्येन जीवनं, सर्वभूतेषु दया, संयमेन मनःशुद्धिः, ज्ञानेन मोक्षः। अतः वयं केवलम् अहं सनातनधर्मस्य अनुयायितुम् अस्ति इति न वदेम, अपि तु अस्माकं जीवनमेव सनातनधर्मस्य रक्षात् स्वरूपं भवतु। अन्ते उपनिषदः प्रार्थनां कुर्मः। ॐ असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्माम् अमृतंगमय। ओम शांति शांति शांति। हरि ओम तत्सत्।
श्रीरामकृष्णार्पणमस्तु. सर्वेभ्यो धन्यवादः. हरिः ओम्.